अनकदुन्दुभे मनः भगवान् आविवेश आयो गोलके अग्निरेव अनता अनकदुन्दुभि त्वं व्यर्थं स्यात् अंसानां भागं नवे भागेन विभागेन केचित् त्वंसेन नारायण रूपेण भागेन केशव रूपेण स स्वयं प्रद्युम्नाविवेशितः पुरुषोत्तमस्तु नन्दग्रह एवं माया सह जातः अनथा देवकी जठरभू इति वद तव सूता इति न इति कथं वदेयुः तन्मात्रा अमिति सुखवाक्यं च विरुद्धेति मायेव रूपान्तरमिति माया निरूपणमेव चतुर्थाध्याये तस्य उत्पत्ति निरूपिताम् उत्पत्ति अनन्तरमेव नन्दस्तु आत्मज उत्पन्नेति सम्भ्रमः एवं सति सर्वेषां चरित्राणाम् अभिनिवेशो भवति जरणं मनसा इति मन उक्तम् आविष्टे भगवती यादृशो जातः तं वर्णयति स बिभ्रदिति पुरुषस्य भगवतो भगवतो धाम तेज आत्मनि बिभ्रदिति ततोऽपि स कान्ति सामर्थ्यादधिकानुभावो निरूपितः तदा राजमानो जात तथा रविरिति सर्वेषां प्रतीत्यार्थमेव अथवा 12 बिम्बान् एव तिष्ठति येषु पुनर्यदा प्रविशति तदा स प्रकाशते तद्वत् तदा तस्य कंसादीनं वयं निवृत्तमिति ज्ञातुमः दुरासद इति कोऽपि निकटे गन्तुं न शक्नोति न वा अधिक्षेपं कर्तुम् अतः क्लेशो दूरे ज्ञापित भूतानां सर्वेषामेव दुष्टानां वा राक्षसादीनां सम्यक् बभूवेति न कोऽपि परीक्षार्थमपि बलात् अपि आगन्तुं शक्तः इति उक्तं हेत्वाचरे सर्वेषु भगवान् यदपि वर्तते तथापि नैवं तेजो अन्यत्रेति षड्पुत्रवधात् पूर्वमेव संकर्षणगर्भः ततः प्रभुति निगौडः गृहीता एव अतः प्रकारान्तरेण स्वस्मिन् विद्यमानं भगवन्तं देवक्यमानित्वानित्यः तथा इति तदपि स्वस्मिन्नेव स्थापनमुचितम् तथापि सर्वलोकरक्षार्थं देवक्यं स्थापितवानिति ज्ञापितुमः जगज्जमङ्गलमिति जगतामेव कल्याणभूतं ननु एवम् आगमनम् आवेश प्रवेशे निर्गमनेन अन्यथा भावो न्यून्याधिक्यं वा भविष्यति आशङ्क्या अच्युता अंशमिति अच्युता च सरल अपि तदर्थम् एव विशेषणं सम्यक् आहितमिति वैददीक्षा प्रकारेण वस्तुतः समादो देवकीं भावयित्वा मनसेव तत्र साक्षात् तेज स्थापितवान् सुरासु तेनेति विवेकार्थमपि पितृनाम्ना निर्देश देवेति तस्य अन्तः प्रवेशेन समादावपि तत्तेजो ग्रहण सामर्थ्यं दौतितम् इयमि देवतारूपा देवतया च तथा सामर्थ्यं सिद्धमेव अतः एव दधार ननु एवं परिद्रुतत्वेन ब्रह्मत्वं भजते इति आशंका सर्वात्मकमिति स हि सर्वेषाम् आत्मा भूतः सर्वरेव ध्येयत इति कारणं न दोषाय तथापि प्रकृते चैतन्यं दिवं वा मानसं प्राप्ततिष्ठतीति षडाणाम् एवेति चेत् तत्र आत्मभूतमिति देवक्या आत्मरूपेण एव प्रविष्ट न तु जीवा चैतन्येन वा प्रविशत तथा प्रविष्ट यथा ज्ञानेन स आत्मानं बिभर्ति अयम् अहम् आत्मा आधारिति तथैव भगवन्तम् आत्मभूतं धृतवती इत्यर्थः अनेन शुद्धम् एव स्वरूपं वसुदेव देवक्यमागतमिति उक्तम् चैतन्य बीजं मंत्रपक्ष अल्पज्ञानं प्रतीत्यार्थम् उक्त्वा वृद्धिराकाशदेव क्रमणेन मायोद्घाटनात् तथा मायया भगवता च उभयोरपि विकृता बुद्धिरुत्पन्ना भवति तदपि न स्वरूपतात् धारणलक्षणात् भगवन्तम् आनीय धृतवती किन्तु यथा सता एव आगत उद्यन्तम् आनन्दकरं चन्द्रकाष्ठा पूर्वाधिक विभर्ति धारणं च मनस्थ एव अविकृतं मनसेति ज्ञापयितुं तशीत प्रत्यय समाधानेन धारणेन च मन एव हेतुः
यदा वसुदेवो भगवदावेशे स्फुरद रूपो जात न तथा देवकी जाते सा देवकी निपुरुषस्य हि तेज स्वतन्त्रमिति विवेकादि सहता चिन्तयानाम् अभिभूयते श्रियास्तु परतन्त्र विवेकादिरहितमिति चिन्ताम् अभिभवान् न शोभते यद्यपि सा देवकी देवतारूप सर्वजगतां निवास भूतस्य भगवतो निवास भूताधिकरणभूता नये स्वाक्यन् विद्यमाने व्योलोमस्य स्वस्य भयं भवति तथा भगवती सर्वमस्ति इति न सर्वस्मात् भगवतो भयम् स्वस्य तो सूत्रामेव जगतो भगवतश्च भगवती निमित्तं च न भयम् एतादृश विदधा नेत्रां न रेजे भगवच्चिन्तया स्वस्य सर्वेषां सुखेतु जातेति बहिरन्तःकरणे अपि चिन्तादीनां मालिन्यान् हेत्वान्तरमपि भोजेन्द्रगृहे कंसगृहे रुद्रा निगडैर्गहिता बहिरागत्य सर्वं सुखदायिनी जाता यथा कुण्डला ज्वलन्ताग्नि भस्मनां रुद्धः अन्तर्ज्वाल एव भवति एवमपि मयि चिन्तादीनां व्यापृता सम्यक् न प्रकाशयुक्ता जाता सर्वधर्मेरेव स्फुरणं दृष्टान्त अन्य निरोधिनो स्फुरणं दृष्टान्तमपि सरस्वती ज्ञान कलयन्ता सती सन्मार्ग प्रवर्तनीय सरस्वती भागवतादि रूपा ज्ञान कलेन ज्ञान वंचकेन अंतस्वसेव तोषम जनयति न बहि प्रकाशेन सर्वेशम यथा कंसेन रुद्धा ग्रह एव प्रकाशमाना जाता न बहि असति तु सतो अपि न प्रकाशति आस्तु स्वयं जानाति दियं प्रोकार जननी अधिकारिणोऽपि परस्मै न प्रयच्छति स ज्ञान कल तेन स्वान्तराङ्गेषु अपि स्वस्मिन् भगवद् आविर्भावस्य संगोपनं सूच्यते येन सर्वेषां सुखदान जाता तस्यापि सुखदान जाते तां वीक्षयति प्रभयो अपि लक्षितां तां वीक्ष कंस प्राह अभयमेव ज्ञापिकया अजित अन्तरोऽस्य भगवान् अस्य मध्ये वर्तयति दष्टासुभैव भवनं विरोचयन्तीति अजितत्वमपि दर्शनेन ज्ञातमम् मध्यस्य त्वाद् अगमान् परमानन्देरदि प्रविष्टे प्राणी सर्वदुःख निवृत्तो भवति इति निश्चयात् अस्य प्रसन्नवदनं त्वमपि दृष्ट्वा भगवान् अस्ति इति निश्चितवान् इत्या शुचिस्मितामिति शुचिः विशुद्धं बाह्यं विकाराजनकत्वं तन्त्रानन्दोभूतं स्मितमस्य प्रसन्नवदनत्वमपि भगवत्कान्तिर्बहिः निःसृतानाम् अन्तर्बहिः ग्रहं च प्रकाशितवती इति अतो भगवान् अस्ति इति निश्चित्य तस्य प्रयोजनान्तर्भावं प्रकरणेन ज्ञात्वा वदति मे प्राण हरो हरि एष एवास्य उदरे प्रकाशति ध्रुवं निश्चितम् अत इयं पुनरेव रूपेण सन्तोषादीनां च न तत्र भगवान् चैव सर्वकथं न दृश्यते तदा गृहाश्रयेति उदरे विद्यमानत्वं तस्य न घटति तस्य अजीवत्वात् तस्मादिति उदरं गृहं प्रविष्ट आत्मनमिति न्यायत अतो हरिरेव हरित्वाद् एव मे प्राणहरः तदा किम् अजां तस्मिन्निति तस्मिन् भगवती प्राणहरण कार्ये वा उपस्थिते पूर्व प्रतीकारार्थं वैयार्थान् यद् किं कर्तव्यमिति विचारम् तुष्टं चेतो प्राणान् हरिष्यदेव अतः आसु मे किं कर्तव्यम् एवं मानयति चेत् तदर्थं तन्त्रो न विहितं विक्रममिति यत यद्यपि मद्लक्षणो जनः अर्थतन्त्र कार्यतन्त्र स्वकार्यवशः तथापि विविक्तमेव न विहिति श्रीवदेव स्वस्य पराक्रमस्य हानिरेव अथवा अयम् उदरस्थो भगवान् यदि अस्माद् अर्थतन्त्र कार्यार्थम् एव समागतो तथा स्वस्य विक्रमं न हन्ति इति नाशयति तुष्टिं न स्थास्यति इत्यर्थः न
नानो तावत् जीवना दृष्टे विद्यमाने यम न मारिष्यति तद्भावे तो अन्य तो अपि त्वया